अपस्मारकुष्ठ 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 क्षयार्षः प्रमेह क्षयार्षः प्रमेह क्षयार्षः प्रमेह ज्वरोन्मादगुल्मादि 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 रोगामहान्तः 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 पिशाचाश्च सर्वे पिशाचाश्च सर्वे पिशाचाश्च सर्वे भवत्पत्रभूतिम् भवत्पत्रभूतिं भवत्पत्रभूतिं विलोक्य क्षणात् विलोक्य क्षणात् विलोक्य क्षणात् तारकारे द्रवन्ते तारकारे द्रवन्ते तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह अपस्मारकुष्ठक्षयार्षः प्रमेह अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः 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 पिशाचाश्च सर्वे भवत्पत्रभूतिम् पिशाचाश्च सर्वे भवत्पत्रभूतिं पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते विलोक्य क्षणात् तारकारे द्रवन्ते विलोक्य क्षणात् तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्य क्षणात् तारकारे द्रवन्ते पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्य क्षणात् तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते. We are going to chant shloka number 26, which starts with Drishiskanda Murtihi Shrutau Skanda Kirtihi. But when we are chanting it together, we will say Drishiskanda Murtis Shrutau Skanda Kirtihi. So because of this reason, we are not going to split the first line into two. We are going to chant it together, but rest of the lines can be into two. Drishiskandamurti Shrutau Skandakirtihi Drishiskandamurti Shrutau Skandakirtihi Drishiskandamurti Shrutau Skandakirtihi Mukhe me pavitram Mukhe me pavitram Mukhe me pavitram Sada taccharitram Sada taccharitram Sada taccharitram Karetasya krityam Karetasya krityam Karetasya krityam Vapustasya bhrityam Vapustasya bhrityam Vapustasya bhrityam Guhe santu Guhe santu Guhe santu Leena mama sesha bhavaha Leena mama shesha bhavaha Leena mama shesha bhavaha Drishiskandamurti Shrutau Skandakirtihi Drishiskandamurti Shrutau Skandakirtihi Drishiskandamurti Shrutau Skandakirtihi Mukhe me pavitram sada taccharitram Mukhe me pavitram sada taccharitram Mukhe me pavitram sada taccharitram Karetasya krityam vapustasya bhrityam Karetasya krityam vapustasya bhrityam Karetasya krityam vapustasya bhrityam
गुहे सन्तु लीना ममाशेषभावाः गुहे सन्तु लीना ममाशेषभावाः गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः मुनीनामुदाहो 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 नृणां भक्तिभाजां नृणां भक्तिभाजां नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति अभीष्टप्रदाः सन्ति अभीष्टप्रदाः सन्ति सर्वत्र देवाः सर्वत्र देवाः सर्वत्र देवाः नृणामन्त्य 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 जानामपि स्वार्थदाने जानामपि स्वार्थदाने जानामपि स्वार्थदाने गुहाद्देवमन्यं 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 न जाने न जाने न जाने न जाने न जाने न जाने मुनीनामुदाहो नृणां भक्तिभाजां मुनीनामुदाहो नृणां भक्तिभाजाम् मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः अभीष्टप्रदाः सन्ति सर्वत्र देवाः अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने नृणामन्त्यजानामपि स्वार्थदाने नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने गुहाद्देवमन्यं न जाने न जाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने
गुहाद्देवमन्यं न जाने न जाने कलत्रं सुता कलत्रं सुता कलत्रं सुता बन्धुवर्गः पशुर्वा बन्धुवर्गः पशुर्वा बन्धुवर्गः पशुर्वा नरो वाथ नारी नरो वाथ नारी नरो वाथ नारी गृहे ये मदीयाः गृहे ये मदीयाः गृहे ये मदीयाः यजन्तो नमन्तस् यजन्तो नमन्तस् यजन्तो नमन्तस् स्तुवन्तो भवन्तम् स्तुवन्तो भवन्तम् स्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु स्मरन्तश्च ते सन्तु स्मरन्तश्च ते सन्तु सर्वे कुमार सर्वे कुमार सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा कलत्रं सुता बन्धुवर्गः पशुर्वा कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः नरो वाथ नारी गृहे ये मदीयाः नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् यजन्तो नमन्तस्तुवन्तो भवन्तम् यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार स्मरन्तश्च ते सन्तु सर्वे कुमार स्मरन्तश्च ते सन्तु सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो मृगाः पक्षिणो मृगाः पक्षिणो दंशकाये च दुष्टास् दंशकाये च दुष्टास् दंशकाये च दुष्टास् तथा व्याधयो तथा व्याधयो तथा व्याधयो बाधकाये मदङ्गे बाधकाये मदङ्गे बाधकाये मदङ्गे भवच्छक्ति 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 तीक्ष्णाग्रभिन्नाः सुदूरे तीक्ष्णाग्रभिन्नाः सुदूरे तीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते विनश्यन्तु ते विनश्यन्तु ते चूर्णितक्रौञ्चशैल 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 मृगाः पक्षिणो दंशकाये च दुष्टास् मृगाः पक्षिणो दंशकाये च दुष्टास् मृगाः पक्षिणो दंशकाये च दुष्टास् तथा व्याधयो बाधकाये मदङ्गे तथा व्याधयो बाधकाये मदङ्गे तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल विनश्यन्तु ते चूर्णितक्रौञ्चशैल
विनश्यन्तु ते चूर्णितक्रौञ्चशैल मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च जनित्री पिता च जनित्री पिता च स्वपुत्रापराधं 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 सहेतेन किं सहेतेन किं सहेतेन किं देवसेनाधिनाथ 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 अहं चातिबालो अहं चातिबालो अहं चातिबालो भवान् लोकतातः भवान् लोकतातः भवान् लोकतातः क्षमस्वापराधं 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 समस्तं महेश समस्तं महेश समस्तं महेश जनित्री पिता च स्वपुत्रापराधं जनित्री पिता च स्वपुत्रापराधं जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ सहेतेन किं देवसेनाधिनाथ सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः अहं चातिबालो भवान् लोकतातः अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश क्षमस्वापराधं समस्तं महेश क्षमस्वापराधं समस्तं महेश जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश
नमः केकिने नमः केकिने नमः केकिने शक्तये चापि तुभ्यं शक्तये चापि तुभ्यं शक्तये चापि तुभ्यं नमश्चागतुभ्यं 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 नमः कुक्कुटाय नमः कुक्कुटाय नमः कुक्कुटाय नमः सिन्धवे नमः सिन्धवे नमः सिन्धवे सिन्धुदेशाय तुभ्यं सिन्धुदेशाय तुभ्यं सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते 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 नमस्ते नमोऽस्तु नमस्ते नमोऽस्तु नमस्ते नमोऽस्तु नमः केकिने शक्तये चापि तुभ्यं नमः केकिने शक्तये चापि तुभ्यं नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमश्चागतुभ्यं नमः कुक्कुटाय नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं नमः सिन्धवे सिन्धुदेशाय तुभ्यं नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु Subramanya Bhujangam, Shloka number 32. Here the first two lines, if they are chanted together, it would sound better. And because we are recording it that way, the last two lines are also recorded together. So you will not have the one line chanting or half a line chanting. You will directly have a two line chanting and the full shloka. जयानंद भूमंजयापारधामं जयामोघकीर्ते जयानंद मूर्ते जयानंद भूमंजयापारधामं जयामोघकीर्ते जयानंद मूर्ते जयानंद भूमंजयापारधामं जयामोघकीर्ते जयानंद मूर्ते जयानंद सिंधो जया शेषबंधो जयत्वं सदा मुक्तिदानेश सूनो जयानंद सिंधो जया शेषबंधो जयत्वं सदा मुक्तिदानेश सूनो जयानंद सिंधो जया शेषबंधो जयत्वं सदा मुक्तिदानेश सूनो जयानंद भूमंजयापारधामं जयामोघकीर्ते जयानंद मूर्ते जयानंद सिंधो जया शेषबंधो जयत्वं सदा मुक्तिदानेश सूनो
जयानन्दभूमञ्जयापारधामञ्जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो जयत्वं सदा मुक्तिदानेशसूनो जयानन्दभूमञ्जयापारधामञ्जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो जयत्वं सदा मुक्तिदानेशसूनो भुजङ्गाख्यवृत्तेन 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 क्लुप्तं स्तवम्यः क्लृप्तं स्तवम्यः क्लृप्तं स्तवम्यः पठेद्भक्तियुक्तो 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 गुहं सम्प्रणम्य गुहं सम्प्रणम्य गुहं सम्प्रणम्य सपुत्रान् कलत्रं सपुत्रान् कलत्रं सपुत्रान् कलत्रं धनं दीर्घमायुः धनं दीर्घमायुः धनं दीर्घमायुः लभेत् स्कन्द लभेत् स्कन्द लभेत् स्कन्द सायुज्यमन्ते नरः सः सायुज्यमन्ते नरः सः सायुज्यमन्ते नरः सः भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः सपुत्रान् कलत्रं धनं दीर्घमायुः सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः लभेत् स्कन्दसायुज्यमन्ते नरः सः लभेत् स्कन्दसायुज्यमन्ते नरः सः भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः